હા ગંગ ગણપતિ જેને આગળ નથી એ વાટતા થઈ દાદા ગમથી વાટકો બરોબર ચાલો ગંગ ગણપતિ નમો મનમાં બોલવાનું ओम नारदवाच प्रणम्यं शीर्षादेकं गौरीपुत्रं विनायकं भक्तावासुरेज्यमाय कामार्थसिद्धे प्रथमं वक्रतुण्डं एकदन्तं सिद्धिकं बुद्धिं बुद्धिं लम्बोदरं ज्येष्ठं विघ्नेश सप्तमं विघ्नराजेन्द्रं धनुर्धराक्षं भागचन्द्रं च दशमं विनायकम् एकादशं गणपतिं द्वादशं गजाननं द्वादशितानि नामानि त्रीणि देवपटेन विद्यार्थी धनार्थी लभ्ये धनम् पुत्रार्थी लभ्ये पुत्रान् मोक्षार्थी लभ्ये गतिं जगत् गणपति स्तोत्रं सर्वैर्मासफलं लभेत् संवत्सरेण सिद्धिं च लभ्ये नात्रशं श्रेष्ठभ्यो ब्राह्मण वेष्टि लिखित्वा समर्पयेत् तस्य विद्या भवित् सर्वा गणेशस्य प्रसादतः गणेशस्य प्रसादतः बस लोटो छे बहनो लई ल्यो भाईओ गणपति दादा ने स्नान करावी दो કઈ કરવાનું નહીં ને